वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य नवाह्निक महाभाष्ये अष्टमाह्निके नपदान्तसूत्रे पदान्तविधिः वरेयलोपः इति पाठ्यांशम् अध्यापयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति। प्रथमः अंशः पदान्तविधि शब्दार्थः। न पदान्त द्विर्वचनवरे पदान्तविधौ न स्थानिवत् इत्युक्तं। पदान्तविधि शब्दस्य को वा अर्थः? पदस्य अन्तः पदान्तः, पदान्तस्य विधिः पदान्तविधिः। अन्तशब्दस्य को वा अर्थः? विधिशब्दस्य को वा अर्थः इति एतस्य विवरणम्। द्वितीयः अंशः विधिशब्दः भावसाधनः कर्मसाधनो वा इति। विधानं विधिः इत्युक्तौ भावसाधनः, विधीयत इति विधिः इत्युक्तौ कर्मसाधनः। अत्र कः ग्राह्यः इति संशयः भवति। यदि भावसाधनः पदान्तकर्मकविधानं, यदि कर्मसाधनः पदान्तस्य स्थाने विधेये इति। तृतीयः अंशः भावसाधने किं प्रयोजनम् इति प्रश्नः। कानि सन्ति, कौ स्तः इत्यादीनि प्रयोजनानि दर्शितानि। अस्ति स्तः सन्ति श्नशोरल्लोपः इति सूत्रेण अल्लोपः कृतः। तत्र अल्लोपस्य यदि स्थानिवत्वं तर्हि यनादेशः प्राप्नोति। भावसाधने पदान्तकर्मकविधाने स्थानिवत्व निषेधात् तत्र यणापत्तिः नास्ति। कौस्तः इत्यत्र आवादेशापत्तिः नास्ति। एवम् अस्मिन् पक्षे षडिकः इति रूपसम्पादनं परमं प्रयोजनं। चतुर्थः अंशः यदि भावसाधनपक्षे षडिकः इति रूपं साध्यते तर्हि षडिकः इत्यत्र यथा जस्त्वं प्राप्तं पदान्तत्वेन तद्वत् वाचिकः वाच् तत्रापि चोः कुः इति कुत्वं प्राप्नोति इति दोषः उक्तः। वाचिकः इति कर्मसाधनपक्षे तत्र दोषः नास्ति, परन्तु षडिकः इत्यत्र दोषः। पञ्चमः अंशः वाचिकषडिकौ न संवदेते इति वर्तते। तत्र उभय संपादनाय कश्चन प्रयत्नः अवश्यं कर्तव्यः। ततः न पदान्तसूत्रे पदान्तविधिशब्दस्य अर्थः कः? वेतस्वान् इत्यत्र ऋत्वं प्राप्नोति किल, तस्य वारणं कथम् इति शङ्का। षष्ठः अंशः पदान्तः इत्यत्र पदे अन्तः पदे परे एवञ्च वेतस्वान् इत्यत्र दोषः नास्ति। पदस्य अन्तः इति पक्षेपि दोषः वार्यते। अन्तिमः अंशः वरे यलोपः। वरे यलोपविधौ स्थानिवत्वं
निषिध्यते इति। वरे यलोपः वरे अयलोपः इति तत्र पक्षभेदाः दृश्यन्ते। अयम् अन्तिमः अंशः। एते अस्य पाठ्यांशस्य मुख्याः अंशाः। उपोद्घातः। न पदान्तसूत्रेण अचः परस्मिन् इति सूत्रेण यत् स्थानिवत्वं प्राप्नोति पदान्तविधौ द्विर्वचनादौ च स्थानिवत्वं निषिध्यते। तत्र प्रथमः अंशः पदान्तविधौ न स्थानिवत् इति। विधिशब्दः भावसाधनपरः। विधानं पदान्तस्य नाम पदान्तकर्मक विधाने यदि स्थानिवत्वं नास्ति इत्युच्यते तर्हि वेतस्वान् वेतस्वान् वेतस शब्दात् ड्मतु प्रत्यये वेतस्वान् इति रूपं निष्पाद्यते। तत्र वेतस् इत्यस्य पदान्तविधौ स्थानिवत्व निषेधेन पदत्वात् ससजुषोरुः ऋत्वं प्राप्नोति। ततः सिद्धान्त्येकदेशिना भसंज्ञा पदसंज्ञायाः बाधिका इत्युक्तौ पूर्वपक्षिणा समानाश्रयत्वं नास्ति, अतः भसंज्ञया पदसंज्ञा न बाध्यते इति समाधानम् उक्तम्। तदनन्तरं सम्प्रतिपदान्तः इति सिद्धान्त्येकदेशिना उपायान्तरम् उक्तम्। सम्प्रतिपदान्तः अत्र समासविषये भेदः वर्तते। सम्प्रतिपदं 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 सहसुपा समासः। सम्प्रतिपदस्य अन्तः सम्प्रतिपदान्तः सम्प्रतिपदान्तविधौ स्थानिवत्वं न भवति इति सिद्धान्त्येकदेशिनः आशयः। अस्मिन् कल्पे विधिशब्दः भावसाधनपरः, परन्तु कश्चन पूर्वपक्षी सिद्धान्त्येकदेशिनः अभिप्रायम् अविज्ञाय सः किं चिन्तयति? सम्प्रतिपदं सम्प्रतिपदम् इति न चिन्तयति। सम्प्रतिपदान्तः सम्प्रतिपदान्तः सम्प्रतिपदान्तस्य विधौ इति चिन्तयति। तदानीं कर्मसाधनत्वमेव स्वीकार्यम्। एवञ्च भावसाधनत्वं स्वीकर्तुं न शक्यते इति पूर्वपक्षी। भावसाधनत्वं यदि स्वीक्रियेत तर्हि ब्रह्मबन्ध्वा ब्रह्मबन्धु शब्दात् ऊङ् सवर्णदीर्घः ब्रह्मबन्धूः तत्र स्थानिवत्वनिषेधेन किं प्राप्नोति? बन्ध् धकारस्य जस्त्वं प्राप्नोति भावसाधनत्वपक्षे। इदानीं सिद्धान्त्येकदेशी पृच्छ्यते भवतः कर्मसाधनत्वं स्वीकृतं भावसाधनत्वपक्षस्वीकारे प्रयोजनं भवति वा न वा इति। तदानीं पूर्वपक्षी कथयति प्रयोजनानि सन्ति। कानि सन्ति? कौस्तः तत्र यणादिकं वार्यते। षडिकः तत्र जस्त्वं कर्तुं शक्यते। शश् शकारस्य जस्त्वम् इति। भावसाधनत्वपक्षे षडिकः इत्यत्र यथा जस्त्वं साधितं स्थानिवत्वनिषेधेन
तद्वत् वाचिकः तत्र पदान्तत्वेन कुत्वं प्राप्नोति। यदि कर्मसाधनत्वं तर्हि वाचिकः सिद्ध्यति, षडिकः न सिद्ध्येत्। यदि भावसाधनत्वं षडिकः सिद्ध्यति, वाचिकः न सिद्ध्येत्। अत एव किमुक्तं वाचिकषडिकौ न संवदेते इति। भाव तत्र यत्नः कृतः, समाधानम् उक्तं। भावसाधनत्वे ब्रह्मबन्ध्वा तत्र जस्त्वं प्राप्नोति किल इति शङ्का कृता। उभयत आश्रयणेनान्तादिवत् इति समाधानम् उक्तम्। अनन्तरं वरेयलोपः तस्य व्याख्यानं कृतं। वरेयलोपविधिं प्रति न स्थानिवत् इति। तत्र वरेयलोपः तदानीं यायावरः आलोपविधिं प्रति स्थानिवत्व निषेधे आलोपः प्राप्नोति इति शङ्का कृता। तदानीं वरे अयलोपः इति न्यासः कृतः। तदनन्तरं वरे यलोपः वरे इति यलोपस्य विशेषणं न इति विचारः तत्र प्रवृत्तः। अचः परस्मिन् पूर्वविधौ इति स्थानिवत्वसूत्रम् अतिदेशसूत्रम् स्थानिवद्भावसम्पादकं सूत्रम्। ततः तस्य निषेधः उच्यते न पदान्तसूत्रेण न पदान्तद्विर्वचनवरेयलोप इत्यादि सूत्रम्। तत्र परनिमित्तः अजादेशः न स्थानिवत् भवति कदा पदान्तद्विर्वचनवरे वरेयलोप इत्यादिषु इति। प्रथमः अंशः पदान्तविधौ न स्थानिवत् इति। यदि पदान्तविधौ स्थानिवत्वं न स्यात् तर्हि वेतस्वान् इत्यत्र दोषः प्रसज्यते इत्युक्तम्। ऋत्वप्रसङ्गः इत्युक्तौ भसंज्ञा बाधिका पदसंज्ञायाः इति सिद्धान्त्येकदेशिना उक्तम्। ततः पूर्वपक्षी साक्षात् परम्परया वा पदान्तकार्यप्रापकः प्रतिबन्धको वा तस्यैव निषेधः। पदसंज्ञां प्रति सकारान्तं भसंज्ञां प्रति अकारान्तं समानाश्रयत्वाभावेन भसंज्ञा पदसंज्ञायाः बाधिका कथं भवति इत्युक्तौ सिद्धान्त्येकदेशी पुनः प्रकारान्तरेण दोषं वारयति। यः सम्प्रति पदान्तः इति। सम्प्रति पदम् इति समासं मत्वा अस्मिन् पक्षे कर्मसाधनत्वं विधिशब्दस्य, पूर्वपक्षे सम्प्रति पदम् इति विग्रहः इति अविज्ञाया सम्प्रति पदान्तः इति विचिन्त्य कर्मसाधनत्वं स्वीकरोति। कर्मसाधनत्वपक्षे वेतस्वान् इत्यत्र दोषः वार्यते। भावसाधनपक्षे दोषः नैव वार्यते इति पूर्वपक्षी कथयति। एवञ्च पदान्तविधौ इत्यत्र वेतस्वान् इत्यत्र यः दोषः उक्तः सः दोषः सम्प्रति पदान्तः इत्यनेन वारितः। तत्र मतद्वयं दृश्यते। पूर्वपक्षिणः एकं मतं, सिद्धान्त्येकदेशिनः एकं मतम्। उभयत्रापि सम्प्रति पदान्तः। विग्रहे तत्र
भेदः वर्तते। इदानीं सिद्धान्त्येकदेशी पृच्छते पूर्वपक्षिणं, भवता नाम पूर्वपक्षिणा किमुक्तं? सम्प्रति पदान्तः सम्प्रति पदान्तः सम्प्रति पदान्तविधौ स्थानिवत्वं न भवति इति। सम्प्रति पदान्तविधौ तदानीं विधिशब्दः कर्मसाधनः, सम्प्रति पदान्तस्य विधौ नाम विधेये, सम्प्रति पदान्तस्य विधेयं किमपि नास्ति। स्थानिवत्व निषेध अनन्तरमेव पदान्तत्वं सम्पाद्यते, तदनन्तरमेव ऋत्वं। स्थानिवत्व निषेधकाले पदान्तस्य किमपि नास्ति, पदान्तस्य स्थाने विधिः नास्ति। एवं रीत्या कर्मसाधनत्वं स्वीकृतं पूर्वपक्षिणा। भावसाधनत्वपक्षे दोषः उक्तः। सम्प्रति पदान्तकर्मकविधानं किल, भावसाधनत्वपक्षे सम्प्रति पदान्तकर्मकविधानं पदचर्मावयवत्वं सिद्धमेव, अतः तस्य वैयर्ध्यं स्थानिवत्वनिषेधस्य वैयर्ध्यम् इति। एवं रीत्या भावसाधनत्व पक्षे दोषः उक्तः। इदानीं सिद्धान्त्येकदेशी पृच्छते भवता कर्मसाधनत्वं स्वीकृतं भवतु, यदि भावसाधनत्वं प्रकृते विधिशब्दस्य स्वीक्रियेत तर्हि तस्य ग्रहणे इष्टं भवति वा अनिष्टमेव भवति वा इति सिद्धान्त्येकदेशी पृच्छति। तदानीं पूर्वपक्षी कथयति भावसाधनत्वस्वीकारे प्रयोजनमपि वर्तते। भावसाधनत्वस्वीकारे कानि सन्ति कौस्तः सन्ति श्नशोरल्लोपः स्तः श्नशोरल्लोपः इति। तत्र अल्लोपस्य यदि स्थानिवत्वं तर्हि यनादेशः स्यात्, कौस्तः इत्यत्र आवादेशः स्यात् इति। पदचरमावयवे कर्तव्ये न स्थानिवत्, नाम पदचरमावयवे कर्तव्ये न स्थानिवत् स्थानिवत्व निषेधः भावसाधनत्वपक्षे। तर्हि स्थानिवत्वं नास्ति आवादेशस्य अथवा कानि सन्ति इत्यत्र यणादेशस्य वा प्रसक्तिः नास्ति इति प्रयोजनं प्रदर्शितं पूर्वपक्षिणा। किञ्च अन्यदपि प्रयोजनं वर्तते। विधिशब्दस्य भावसाधनत्वे षडिकश्चापि सिद्धो भवति। षडिकः कथं षडिकः इति रूपं? षडङ्गुलिः अनुकम्पितः, अनुकम्पायां षडङ्गुलि शब्दात् बह्वजो मनुष्यनाम्नः ठज्वा इति सूत्रं। तेन सूत्रेण ठच् प्रत्ययः, ठस्य इकादेशः। शश अंगुलि षडंगुलि इक ठाजादूर्ध्वं द्वितीयादचः, द्वितीयादचः ठाजादूर्ध्वं यद्वर्तते तस्य लोपः। शश ङ्गुलि ङ्गुलि शब्दस्य लोपः। शश शश इक अंगुली इत्यत्र अकारः वर्तते। शश अ शश इक अकारलोपे तत्र षडंगुलि इति किल
అంతర్వర్తి విభక్త్యా షట్ అంగుళయః इति किल विग्रहः प्रदर्श्यते तत्र विभक्तिः वर्तते विभक्तिः लुप्ता तस्याः सम्पादनेन अंतर्वर्ति विभक्त्या पदान्तत्वस्य सिद्धत्वेन पदान्तत्वं सिद्धमेव पदान्तता विधानम् इदानीं नापेक्ष्यते अतः स्थानिवत्व निषेधस्य प्रसक्तिः नास्ति तर्हि शश इत्यस्य स्थानिवत्व निषेधाभावे पदत्वं भसंज्ञया बाधः नास्ति भसंज्ञा कस्य भवति अकारान्तस्य भसंज्ञा एवञ्च शश इत्यस्य पदान्तत्वस्य सिद्धत्वात् जस्त्वेन षडङ्गुलिः इति रूपं सिद्ध्यति यदि कर्मसाधनत्वं स्वीक्रियेत पदान्तस्य स्थाने विधिः इदानीं पदान्तस्य स्थाने किं क्रियते जस्त्वं क्रियते तदानीं स्थानिवत्व निषेधः तर्हि स्थानिवत्व निषेधे भसंज्ञया पदसंज्ञायाः बाधः स्यात् उभयोः समानाश्रयत्वात् तदानीं जस्त्वं न सिद्ध्येत् अतः भावसाधनत्वस्वीकारेण षडिकः इति रूपं सिद्ध्यति पुनः सिद्धान्त्येकदेशी आक्षिपति भावसाधनत्वे षडिकः इति रूपं सिद्ध्यति भवतु तुल्ययुक्त्या वाचिकः इति रूपं न सिद्ध्येत् कुतः यथा तत्र पदान्तत्वेन जस्त्वं कृतं तथा अत्रापि वाच् इत्यस्य पदान्तत्वेन कुत्वं प्राप्नोति तर्हि वाचिकः इति रूपं न सिद्ध्यति कथं वाचिकः इति रूपं वाचि आशीः यस्य सः वागाशीः अनुकंपितः वागाशीः बह्वचो मनुष्यनाम्नः ठज् वा पूर्ववत् ठच् प्रत्ययः ठाजादूर्ध्वं द्वितीयादचः ठाजादूर्ध्वं द्वितीयादचः लोपे वाच् इक वाचिक इति इदानीं वाचिकः इति रूपं सम्पादितं भावसाधनत्वपक्षे षडिकः इत्यत्र यथा जस्त्वं पदान्तत्वेन जस्त्वं तथा वाचिकः इत्यत्रापि स्थानिवत्वनिषेधस्य प्राप्तिः न अतः पदान्तत्वात् कुत्वं प्राप्नोति भसंज्ञया पदसंज्ञायाः बाधः नास्ति समानाश्रयत्वा भावात् तटस्थः पृच्छति यदि भावसाधनत्वं षडिकः इति रूपं सिद्ध्यति वाचिकः इति रूपं न सिद्ध्यति यदि नाम वाचिकः इत्यत्र स्थानिवत्वमपेक्ष्यते षडिकः इत्यत्र स्थानिवत्व निषेधः अपेक्ष्यते कर्मसाधनत्वे वाचिकः इति रूपं सिद्ध्यति परन्तु षडिकः इति रूपं न सिद्ध्येत् एवञ्च कर्मसाधनत्वे दोषः भावसाधनत्वेपि दोषः वाचिकषडिकौ न संवदेते एकस्मिन् पक्षे वाचिकः षडिकः इति रूपद्वयं न सिद्ध्यति इति आक्षेपः कृतः परिहारः उच्यते कर्तव्यः अत्र यत्नः कर्तव्यः कश्चन
प्रयत्नः कर्तव्यः। कथं प्रयत्नः कर्तव्यः? एकाक्षर पूर्वपदानाम् उत्तरपदलोपः वक्तव्यः इति। एकाक्षर पूर्वपदानाम् उत्तरपदलोपः। वाच् आशीः, आशीः शब्दस्य लोपः। अस्य लोपस्य अध्यलादेशत्वेन स्थानिवत्वं नास्ति। अचः परस्मिन् पूर्वविधौ इति सूत्रेण स्थानिवत्वं न प्रवर्तते। अनन्तरं षडिकः शशष्टाजादिवचनात् सिद्धं ङ्गुलि इत्यस्य लोपः। ठाजादूर्ध्वं द्वितीयादचः ङ्गुलि। एवञ्च अत्र प्रयत्नः कृतः, अतः स्थानिवत्वनिषेधस्य वा स्थानिवत्वस्य वा अपेक्षा नास्ति। तदानीं विधिशब्दस्य भावसाधनत्वम् इति किल एतावत्पर्यन्तम् उक्तं। यदि विधिशब्दस्य भावसाधनत्वं तर्हि ब्रह्मबन्ध्वा, ब्रह्मबन्धु शब्दः। ऊङ् उतः ऊङ् सवर्णदीर्घः, ब्रह्मबन्धू। अत्र तृतीया एकवचनं ततः यणादेशः ब्रह्मबन्ध्वा। ब्रह्मबन्धू सवर्णदीर्घस्य एकादेशस्य तत्र परादिवद्भावेन ऊङ्त्वात् ब्रह्मबन्ध, ब्रह्मबन्ध स्वादिश्वसर्वनामस्थाने इति पदत्वात् जस्त्वं प्राप्नोति। जस्त्वापत्तिः दोषः भावसाधनपक्षे इत्युक्तौ अयं दोषः परिह्रियते। कथम्? उभयत आश्रयणे नान्तादिवत् पूर्वान्तवद्भावः परादिवद्भावः उभयमपि अत्र आवश्यकम्। पूर्वान्तवद्भाव परादिवद्भावयोः अन्तादिवत् इति सूत्रं न प्रवर्तते। कुतः? उभयत आश्रयणे नान्तादिवत्, अन्तादिवद्भावः न भवति। अन्तादिवच्च इति सूत्रस्य तत्र प्रवृत्तिः न भवति। एवञ्च भावसाधनत्वपक्षे ब्रह्मबन्ध्वा इत्यत्र यः दोषः उक्तः सः वारितः। भावसाधनत्वपक्षे वेतस्वान् इत्यत्र एकः दोषः आदावेव प्रदर्शितः। स च कथं वार्यते? वाचिकविषये यत्नः कृतः, षडिकविषये यत्नः कृतः, ब्रह्मबन्ध्वा तत्रापि दोषः वारितः। उभयत आश्रयणे नान्तादिवत् इति। प्रकृते वेतस्वान् इत्यत्र दोषः कथं वार्यते इति प्रश्नः। तत्र उच्यते नैवं विज्ञायते पदस्यान्तः पदान्तः, पदान्तस्य विधिः पदान्तविधिः। पदस्य अन्तः पदान्तः इति नात्र उच्यते विवक्ष्यते, किन्तु पदे अन्तः पदान्तः इति। पदान्तस्य विधिः पदान्तविधिः पदान्तविधिं प्रति। वेतस्वान् ड्मतुप् तत्र प्रत्ययः न तु पदम्। अतः अत्र पदान्तविधावेव पदे परे यत् कार्यं क्रियते तत्रैव स्थानिवत्वनिषेधः। प्रकृते स्थानिवत्वनिषेधस्य प्राप्तिः नास्ति। एवञ्च समानाश्रयत्वेन भसंज्ञया पदसंज्ञायाः बाधः। पदत्वाभावेन सकारस्य पदान्तत्वाभावात् ऋत्वप्रसक्तिः
नास्ति इति भावसाधनत्वपक्षे वेतस्वान् इत्यत्र दोषः वारितः। इदानीं सिद्धान्त्येकदेशी कथयति पदस्य अन्तः पदान्तः तत्पक्षेपि दोषः वार्यते। तत्र भसंज्ञा बाधिका भविष्यति। कथं भविष्यति इत्युक्तौ अन्यान्यपि पदकार्याणि तत्र उपप्लवन्ते। पदकार्याणि नाम पदचरमावयवकार्याणि। पदचरमावयवकार्याणि इत्युक्तौ ऋत्वं वेतस्वान् ऋत्वम्, अन्यत्र जस्त्वं ऋत्वजस्त्वादीनि। तथा ऋत्वादिप्रापक पदसंज्ञारूपं यद्वर्तते तदपि अत्र तस्यापि उपप्लवः भवति। नाम तेषामपि पदान्तविधिशब्देन ग्रहणं भवति। प्रकृते यथा ऋत्वजस्त्वादीनां ग्रहणम् एवं पदसंज्ञायाः प्रतिबन्धकं यत् नाम पदान्तता प्रतिबन्धिका भवति भसंज्ञा, तदपि पदचरमावयवकार्यं भवति। तथा च पदान्तविधित्वेन भत्वे नाम भसंज्ञायामपि स्थानिवत्वनिषेधः। तदानीं सान्तस्य वेतस्, सान्तस्य भत्वं, सान्तस्य पदत्वं समानाश्रयत्वं वर्तते। भत्वेन पदत्वस्य बाधः। भत्वेन पदत्वस्य बाधात् वेतस् इत्यस्य पदत्वाभावेन तत्र ऋत्वस्य आपत्तिः नास्ति। इदानीं वरेयलोपः इत्यंशः विव्रियते। वरेयलोपः, वरे इति यलोपस्य विशेषणं। वरेयलोपविधिं प्रति न स्थानिवत् इति किल। एवं चेत् यायावरः अत्र स्थानिवत्वं न स्यात्। यायावरः आलोपविधिं प्रति स्थानिवत्वनिषेधः। अर्थात् यायावरः इति कथं? या धातोः यङन्तात् यायाय संयङोः द्वित्वादिकं कृतं। यायाय ततः यश्च यङः, यङन्तात् वरच् प्रत्ययः। यायाय वर, तत्र यायाय अकारलोपः अनन्तरं यलोपः यायावर। इदानीम् आलोपः प्राप्नोति। आलोपे कर्तव्ये तत्र यायाय इत्यत्र अल्लोपः कृतः, तस्य स्थानिवत्वं। भवता किमुक्तं? वरे यलोपविधिं प्रति स्थानिवत्वनिषेधः। यलोपः नास्ति प्रकृते, आलोपविधिः। यदि आलोपविधिं प्रति स्थानिवत्वं स्यात् तर्हि अत्र किं प्राप्नोति? आलोपः प्राप्नोति। आतोलोप इति च आलोपः। एवं स्थिते अयं दोषः परिह्रियते। नैष दोषः कथं परिहारः? वरेयलोपः इत्यस्य स्थाने वरे अयलोपः इति विभागः क्रियते, न्यासः क्रियते। नाम वरेलोपं प्रति, वरे यलोपं प्रति एवं अलोपविधिं प्रति स्थानिवत्वनिषेधः। यायावरः इत्यत्र
ఆకారస్య లోపే కర్తవ్యే అల్లోపస్య స్థానివత్వ నిషేధః. ఏవం రీత్యా అయం దోషః వారితః. యద్యేవం స్యాత్ నామ యాయావరః ఇత్యత్ర లోపవారణాయ వరే అయలోపవిధిః ఇత్యుక్తం. యద్యేవం తర్हि యాతిః తత్ర దోషః ప్రసజ్యతే. యాతిః యঙంతాత్ యాతేః క్తిచ్ క్తౌ చ సంజ్ఞాయాం అనేన సూత్రేణ క్తిచ్ ప్రత్యయః యాయాయ తి అకారలోపః యకారలోపః పునః ఆకారలోపః యకారలోపః యాతిః. ఇదానీం ఆలోపవిధిం ప్రతి కిముక్తం తత్ర యథా యాయావరః ఇత్యత్ర ఆలోపవిధిం ప్రతి స్థానివత్వ నిషేధః ఏవమేవ ప్రకృతేపి స్థానివత్వ నిషేధః. తర్हि యది స్థానివత్వ నిషేధః తదనీం అవర్ణపరత్వాభావేన ఆలోపః అత్రాపి న భవేత్. యథా యాయావరః తదనీం యాతిః ఇతి ఇష్టం రూపం న సిద్ధ్యేత్. అయం దోషః. తదనీం సిద్ధాంతః ఉచ్యతే అథవా యోగ విభాగः కరిష్యతే ఇతి. వరే ఇది అన్యత్ యలోప ఇది అన్యత్. వరే లుప్తం న స్థానివత్ యలోపవిధిం ప్రతి న స్థానివత్ ఇతి. వరే లుప్తం న స్థానివత్ అల్లోపస్య స్థానివత్వ నిషేధః కుత్ర యాయావరః. యాతిః ఇత్యత్ర వరే లుప్తం నాస్తి అతః స్థానివత్వ నిషేధः నాస్తి. స్థానివత్వం భవతి ఆలోపः సిద్ధ్యతి. వరే లుప్తం న స్థానివత్ యలోపవిధిం ప్రతి న స్థానివత్. యలోపవిధిం ప్రతి న స్థానివత్ కండూతిః కండూయతి యలోపవిధిం ప్రతి స్థానివత్వ నిషేధేన అల్లోపస్య స్థానివత్వాభావాత్ తత్ర యలోపః సిద్ధ్యతి. కండూతిః ఇతి. కండూతిః इति उदाहरणं न भवति इत्युच्यते. कंडूतिः इति कथं निष्पन्नं भवति? कंडूयमात्मनः इच्छति सुप आत्मनः क्यच्. कंडूयतेः क्यच् प्रत्ययः क्यजन्तात् तिन् प्रत्यये कंडूय तत्र या इत्यत्र अल्लोपः यलोपः पुनः अल्लोपः यलोपः कंडूतिः. इति किल उदाहरणमुक्तं. यलोपविधिं प्रति न स्थानिवत् स्थानिवत्व निषेधेन यलोपः सिद्धः इति. इदमपि न प्रयोजनं. कुतः? क्वौ लुप्तं न स्थानिवत् इति वक्ष्यते, तेनैव एतदपि सिद्ध्यति. इदानीं प्रयोजनान्तरमुच्यते. इदं तर्हि प्रयोजनम् इति. सौरी सूर्य शब्दात् सास्य देवता अन्प्रत्यये आदिवृद्धौ ततः ङीपे सौर्य आ ई एवं स्थिते यस्येति च इति द्वयोः अकारयोः लोपः. ईकारं पुरस्कृत्य एकः, अनं पुरस्कृत्य निमित्तीकृत्य
अपरः सौर्य ई इदानीं स्थानिवत्व निषेधः स्यात् तर्हि कथं भवति इति चिन्तनीयम्। प्रथमतः अल्लोपयोः यदि स्थानिवत्वं स्यात् तर्हि यकारस्य उपधात्वं न स्यात्। अल्लोपस्य पूर्वस्य परस्य च यदि स्थानिवत्वं स्यात् तर्हि उपधात्वं न स्यात्। यदि उपधात्वं न स्यात् सूर्यतिष्यागस्य मत्स्यानां य उपधायाः इति सूत्रेण यलोपः न सिद्ध्येत्। अतः स्थानिवत्व निषेधः वक्तव्यः इति। स्थानिवत्व निषेधे तर्हि कथम् उपधात्वं सौर्य ई एवं वर्तते किल। यकारलोपः कथम् इत्युक्तौ असिद्धपदत्राभात् द्वितीयस्य अल्लोपस्य एकस्य उभयोः मध्ये समानाश्रयत्वेन एकस्य असिद्धत्वम् अन्यस्य सिद्धत्वम्। एकस्य सिद्धत्वेन कस्य सिद्धत्वम् अल्लोपस्य सिद्धत्वम् अन्यस्य असिद्धत्वम्। एवञ्च उपधात्वं सिद्ध्यति। अतः उपधात्वेन सूर्यतिष्यागस्य मत्स्यानां य उपधायाः इति यलोपः सिद्ध्यति। सौरी इति रूपम् इष्टं निष्पन्नं भवति इत्युक्तम्। एवञ्च स्थानिवत्व निषेधः अत्र अपेक्ष्यते इति। एतदपि प्रयोजनं प्रत्याख्यायते। क्वि लुगुपधात्व इति उपधात्वनिमित्तक कार्ये स्थानिवत्वं नास्ति, स्थानिवत्वं निषिध्यते इति वक्ष्यमाणवार्तिकेनैव इष्टसिद्ध्या सौरी इति एतदपि प्रयोजनं भवितुं नार्हति इति निरस्तं। समाप्तम्।